महामायिनेऽनन्तकल्याणधाम्ने निरस्ताघसङ्घाय सर्वोत्तमाय स्वभक्तावनुपातदीक्षाय शश्वत् नमस्कुर्महे वीरनारायणाय। निहत्यासुरं शङ्खमब्देशकाशात् श्रुतीनां समुद्धारमातन्वते ते महामीनरूपाय लोकैककर्त्रे नमस्कुर्महे वीरनारायणाय। सुराणां सुधालब्धये क्षीरसिन्धुं बलान्मध्नतां मन्दरे मज्जमाने तमुद्बिभ्रते कूर्मरूपं गृहीत्वा नमस्कुर्महे वीरनारायणाय। हिरण्याक्षदैत्यं महाम्बोधिगर्भे गृहीत्वा महीं वर्तमानं बलिष्ठं निहत्यावनेह क्रोडरूपेण पात्रे नमस्कुर्महे वीरनारायणाय। सुतद्वेषिणं दैत्यराजं नखाग्रैः विदार्य स्वभक्तस्य संरक्षकाय नृसिंहाय संस्मृत्य दुःखच्छिदेते नमस्कुर्महे वीरनारायणाय। बलेर्गर्विणः कर्वरूपेण गर्वं सुपर्वावमन्तुर्निरस्य त्रिलोकीं सुरेन्द्रस्य दात्रे जगत्क्षेमकर्त्रे नमस्कुर्महे वीरनारायणाय। भृगोरन्वये योऽवतीर्योद्भटानां नृपाणां निहन्त्रे कुठारेण रोषात् मृधे रैणुकेयाय भूमे प्रदात्रे नमस्कुर्महे वीरनारायणाय। महासेतुमब्धौ विधायासु तीर्त्वा प्लवङ्गैस्तमब्धिं पतिं कोणपाणां निहत्यादिमुन्मूलयित्रे सुराणां नमस्कुर्महे वीरनारायणाय। यदोरन्वये सीरिणा साकमेत्य क्षितौ भारभूतासुराणां निहन्त्रे जगत्पापतापापहृत्कृष्णनाम्ने नमस्कुर्महे वीरनारायणाय। दयां तन्वते यज्ञमार्गं निषिध्य प्रियप्राणिने बुद्धरूपाय तुभ्यं ततो म्लेच्छ संहारिणे कल्किने च नमस्कुर्महे वीरनारायणाय। अनन्तावताराय तत्तच्चरित्रैः अनन्ताय शान्ताय शाश्वतमाय अविद्याविहीनाय वेद्याय वेद्यैः नमस्कुर्महे वीरनारायणाय। नमः सच्चिदानन्दरूपाय तुभ्यं नमः स्वानुभूत्यैकमानाय तुभ्यं नमः कल्पितानल्पविश्वाश्रयाय प्रियायात्मने वीरनारायणाय। इति स्तुत्वा चतुर्वक्त्रः परमात्मनमीश्वरं प्रणनाम च साष्टाङ्गं दण्डवद्धरणीतले। उत्तिष्ठोत्तिष्ठ भद्रन्ते कमलासन पद्मभूः स्तुत्यानया प्रसन्नोऽस्मि वरं वरय वाञ्छितं। स्तोत्रमेतन्मया प्रोक्तं ये पठिष्यन्ति मानवाः तेषां प्रसन्नो वरदो भवान् भवितुमर्हति। त्वया कृतमिदं स्तोत्रं यः पठिष्यन्ति मानवाः तेभ्योऽहं सम्प्रयच्छामि भक्तेभ्यो वाञ्छितं फलम्। विद्यार्थी प्राप्नुयाद्विद्यां धनार्थी धनमाप्नुयात् कन्यार्थी प्राप्नुयात् कन्यां कुलशीलगुणान्विताम्। रोगान्मुच्यते रोगी च बद्धो मुच्यते बन्धनात् ऋणान्मुच्येदृणग्रस्तः समरे जयमाप्नुयात्। इदं पुंसवनं स्तोत्रम् इदं स्वस्त्ययनं परम् धन्यं यशस्यमायुष्यं तुष्टिपुष्टिप्रदं त्विदम्। बहुनात्र किमुक्तेन योधीते स्तोत्रमन्वहं ब्रह्ममेतत् सदा तस्य सन्निधौ निवसाम्यहम्। महामायिनेऽनन्तकल्याणधाम्ने निरस्ताघसङ्घाय सर्वोत्तमाय स्वभक्तावनुपातदीक्षाय शश्वत् नमस्कुर्महे वीरनारायणाय। निहत्यासुरं शङ्खमब्देशकाशात् श्रुतीनां समुद्धारमातन्वते ते महामीनरूपाय लोकैककर्त्रे नमस्कुर्महे वीरनारायणाय। सुराणां सुधालब्धये क्षीरसिन्धुं बलान्मध्नतां मन्दरे मज्जमाने तमुद्बिभ्रते कूर्मरूपं गृहीत्वा नमस्कुर्महे वीरनारायणाय। हिरण्याक्षदैत्यं महाम्बोधिगर्भे गृहीत्वा महीं वर्तमानं बलिष्ठं निहत्यावनेह क्रोडरूपेण पात्रे नमस्कुर्महे वीरनारायणाय। सुतद्वेषिणं दैत्यराजं नखाग्रैः विदार्य स्वभक्तस्य संरक्षकाय नृसिंहाय संस्मृत्य दुःखच्छिदेते नमस्कुर्महे वीरनारायणाय। बलेर्गर्विणः कर्वरूपेण गर्वं सुपर्वावमन्तुर्निरस्य त्रिलोकीं सुरेन्द्रस्य दात्रे जगत्क्षेमकर्त्रे नमस्कुर्महे वीरनारायणाय। भृगोरन्वये योऽवतीर्योद्भटानां नृपाणां निहन्त्रे कुठारेण रोषात् मृधे रैणुकेयाय भूमे प्रदात्रे नमस्कुर्महे वीरनारायणाय। महासेतुमब्धौ विधायासु तीर्त्वा प्लवङ्गैस्तमब्धिं पतिं कोणपाणां निहत्यादिमुन्मूलयित्रे सुराणां नमस्कुर्महे वीरनारायणाय। यदोरन्वये सीरिणा साकमेत्य क्षितौ भारभूतासुराणां निहन्त्रे जगत्पापतापापहृत्कृष्णनाम्ने नमस्कुर्महे वीरनारायणाय। दयां तन्वते यज्ञमार्गं निषिध्य प्रियप्राणिने बुद्धरूपाय तुभ्यं ततो म्लेच्छ संहारिणे कल्किने च नमस्कुर्महे वीरनारायणाय। अनन्तावताराय तत्तच्चरित्रैः अनन्ताय शान्ताय शाश्वतमाय अविद्याविहीनाय वेद्याय वेद्यैः नमस्कुर्महे वीरनारायणाय। नमः सच्चिदानन्दरूपाय तुभ्यं नमः स्वानुभूत्यैकमानाय तुभ्यं नमः कल्पितानल्पविश्वाश्रयाय। प्रियायात्मने वीरनारायणाय। इति स्तुत्वा चतुर्वक्त्रः परमात्मनमीश्वरं प्रणनाम च साष्टाङ्गं दण्डवद्धरणीतले। उत्तिष्ठोत्तिष्ठ भद्रन्ते कमलासन पद्मभूः स्तुत्यानया प्रसन्नोऽस्मि वरं वरय वाञ्छितं। स्तोत्रमेतन्मया प्रोक्तं ये पठिष्यन्ति मानवाः तेषां प्रसन्नो वरदो भवान् भवितुमर्हति। त्वया कृतमिदं स्तोत्रं यः पठिष्यन्ति मानवाः तेभ्योऽहं सम्प्रयच्छामि भक्तेभ्यो वाञ्छितं फलम्। विद्यार्थी प्राप्नुयात् विद्यां धनार्थी धनमाप्नुयात् कन्यार्थी प्राप्नुयात् कन्यां कुलशीलगुणान्विताम्। रोगान्मुच्यते रोगी च बद्धो मुच्यते बन्धनात् ऋणान्मुच्ये ऋणग्रस्तः समरे जयमाप्नुयात्। इदं पुंसवनं स्तोत्रम् इदं स्वस्त्ययनं परं धन्यं यशस्यमायुष्यं तुष्टिपुष्टिप्रदं त्विदम्। बहुनात्र किमुक्तेन योधीते स्तोत्रमन्वहं ब्रह्ममेतत् सदा तस्य सन्निधौ निवसाम्यहम्। महामायिनेऽनन्तकल्याणधाम्ने निरस्ताघसङ्घाय सर्वोत्तमाय स्वभक्तावनुपातदीक्षाय शश्वत् नमस्कुर्महे वीरनारायणाय। निहत्यासुरं शङ्खमब्देशकाशात् श्रुतीनां समुद्धारमातन्वते ते महामीनरूपाय लोकैककर्त्रे नमस्कुर्महे वीरनारायणाय। सुराणां सुधालब्धये क्षीरसिन्धुं बलान्मध्नतां मन्दरे मज्जमाने तमुद्बिभ्रते कूर्मरूपं गृहीत्वा नमस्कुर्महे वीरनारायणाय। हिरण्याक्षदैत्यं महाम्बोधिगर्भे गृहीत्वा महीं वर्तमानं बलिष्ठं निहत्यावनेह क्रोडरूपेण पात्रे नमस्कुर्महे वीरनारायणाय। सुतद्वेषिणं दैत्यराजं नखाग्रैः विदार्य स्वभक्तस्य संरक्षकाय नृसिंहाय संस्मृत्य दुःखच्छिदेते नमस्कुर्महे वीरनारायणाय। बलेर्गर्विणः कर्वरूपेण गर्वं सुपर्वावमन्तुर्निरस्य त्रिलोकीं सुरेन्द्रस्य दात्रे जगत्क्षेमकर्त्रे नमस्कुर्महे वीरनारायणाय। भृगोरन्वये योऽवतीर्योद्भटानां नृपाणां निहन्त्रे कुठारेण रोषात् मृधे रैणुकेयाय भूमे प्रदात्रे नमस्कुर्महे वीरनारायणाय। महासेतुमब्धौ विधायासु तीर्त्वा प्लवङ्गैस्तमब्धिं पतिं कोणपाणां निहत्यादिमुन्मूलयित्रे सुराणां नमस्कुर्महे वीरनारायणाय। यदोरन्वये सीरिणा साकमेत्य क्षितौ भारभूतासुराणां निहन्त्रे जगत्पापतापापहृत्कृष्णनाम्ने। नमस्कुर्महे वीरनारायणाय। दयां तन्वते यज्ञमार्गं निषिध्य प्रियप्राणिने बुद्धरूपाय तुभ्यं ततो म्लेच्छ संहारिणे कल्किने च नमस्कुर्महे वीरनारायणाय। अनन्तावताराय तत्तच्चरित्रैः अनन्ताय शान्ताय शाश्वतमाय अविद्याविहीनाय वेद्याय वेद्यैः नमस्कुर्महे वीरनारायणाय। नमः सच्चिदानन्दरूपाय तुभ्यं नमः स्वानुभूत्यैकमानाय तुभ्यं नमः कल्पितानल्पविश्वाश्रयाय प्रियायात्मने वीरनारायणाय। इति स्तुत्वा चतुर्वक्त्रः परमात्मनमीश्वरं प्रणनाम च साष्टाङ्गं दण्डवद्धरणीतले। उत्तिष्ठोत्तिष्ठ भद्रन्ते कमलासन पद्मभूः स्तुत्यानया प्रसन्नोऽस्मि वरं वरय वाञ्छितं। स्तोत्रमेतन्मया प्रोक्तं ये पठिष्यन्ति मानवाः तेषां प्रसन्नो वरदो भवान् भवितुमर्हति। त्वया कृतमिदं स्तोत्रं यः पठिष्यन्ति मानवाः तेभ्योऽहं सम्प्रयच्छामि भक्तेभ्यो वाञ्छितं फलम्। विद्यार्थी प्राप्नुयात् विद्यां धनार्थी धनमाप्नुयात् कन्यार्थी प्राप्नुयात् कन्यां कुलशीलगुणान्विताम्। रोगान्मुच्यते रोगी च बद्धो मुच्यते बन्धनात् ऋणान्मुच्ये ऋणग्रस्तः समरे जयमाप्नुयात्। इदं पुंसवनं स्तोत्रम् इदं स्वस्त्ययनं परं धन्यं यशस्यमायुष्यं तुष्टिपुष्टिप्रदं त्विदम्। बहुनात्र किमुक्तेन योधीते स्तोत्रमन्वहं ब्रह्ममेतत् सदा तस्य सन्निधौ निवसाम्यहम्। इति श्रीभविष्योत्तरपुराणे उत्तरखण्डे श्रीवीरनारायणस्तोत्रं सम्पूर्णम्।